मलापकर्षणस्नानम् ॐ श्री भवानी शंकराभ्यां नमः ॐ श्री चक्रसहितसकलदेवताय नमः श्री गुरुभ्यो नमः अध मलापकर्षणस्नानं समर्पयामि अध मधुस्नानं मधुवातारुदायते मधुक्षरन्ति सिन्धवः माध्वीर्नश्वनोषधिः मधुनक्तं तुलसी मधुमात्पाकुं रजः मधुद्यौरस्तुनः पिता मधुमानो वनस्पतिर्मधुमागुं अस्तु सूर्यः माध्वीर्भावो भवन्तुनः मधुनो मदव्यां परमानाद्यं वीर्यं तेनाहं मधुनो मदव्येन परमेनाद्यदेन्यवीर्येण परमो नादो मदव्योऽसामि ॐ श्री भवानी शंकराभ्यां नमः ॐ श्री चक्रसहितसकलदेवताय नमः श्री गुरुभ्यो नमः